सूर्य कवचम। प्रेमीजनों, यह सूर्य कवच हर प्रकार से मनुष्य के जीवन में कवच का कार्य करता है। यानी यह सूर्य कवच इसे सुनने वाले का हर प्रकार से सुरक्षा करता है। भगवान सूर्य देव को प्रणाम करके ध्यान पूर्वक सूर्य कवच सुनिए और हो सके तो साथ साथ इसका पाठ भी करिए। ओम सूर्याय नमः। घृणिर्मे शीर्षकं पातु, सूर्य पातु ललाटकम्। आदित्यः पातु नेत्रे द्वे, श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु, पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्टांशु, धरोष्ठमहर्पतिः। दन्तान् पातु जगच्चक्षुः, जिह्वान् पातु विभावसुः। वक्त्रं पातु सहस्रांशु, चिम्बुकं पातु शङ्करः। पार्श्वे पातु पतङ्गश्च, पृष्ठं पातु प्रभाकरः। कुच्छिन्दीनमणिः पातु, मध्यं पातु प्रजेश्वरः। पात्वं शूलामलिनाभिं, मेकटिं पात्वराग्रणिः। उरु पातु ग्रहपतिः, जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु, गुल्फो पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे, पातु मित्रोऽखिलं वपुः। इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः। स दीर्घायुष्मदा भोगी, स्थिरसम्पद्विजायते। धर्मसञ्चारिणो लोके, त्रये श्रीसूर्यवर्मणा। आवृत्तं पुरुषं दुष्टुं, सक्ता भयविह्वला। मित्रयन्तोद्भवस्तं, तिरस्कर्तु ददक्षमः। विरोधिनस्तु सर्वत्र, तदाचरणतत्परः। दारिद्र्यं चैव दौर्भाग्यं, मारकस्त्विह दह्यते। सूर्येति सूर्यराजेति, मित्रेति सुमना स्मरन्। पुमान् प्राप्नुयात् दुःखं, शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं, सूर्येणा सुप्रकल्पितं। कवचं धारयेद्यस्तु, तस्य स्यादखिलं वशम्। सदा गदाधरस्यापि, छेत्तुं किंच तदक्षयम्। तस्य हस्ते च सर्वापि, सिद्धिप्रत्ययदायिनिः। सुखस्वपे यदा सुरः, स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्योस्तवान् सप्त, समक्षं हृदये मुदा। स गृणी सूर्य आदित्य, स्तपन् सविता रवि। कर्म साक्षी दिनमणि, मित्रो भानुर्विभुर्हरिः। द्वादशैतानि नामानि, त्रिसन्ध्यं यः पठेन्नरः। तस्य मृत्युभयं नास्ति, सुपुत्रो विजये भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वा, सन्मन्त्रपद्धतिं। विज्ञायाष्टाक्षरीमेतां, ओङ्कारादि जपेत् कृति। मन्त्रात्मकमिदं वर्मं,
मन्त्रवन्दोत्पये तथा अमन्द विदुषः पुंसो दातुं दद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। श्रीगणेशाय नमः। अथ श्री सूर्याष्टोत्तर शतनाम स्तोत्रम्। श्रीवैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितम् धौम्येन तु यथा प्रोक्तं प्रार्थयसु महात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणुभूपते सूर्योर्मा भगस्त्वष्टा पुषार्कः सविता रविः गभस्ति मानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्धो वैश्रवणो यमः वैद्युतो जाठरश्चाङ्ग्री रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पच्छामासा ऋतुस्तथा संवत्सरकरो स्वस्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः कालाध्यक्षः वरुणः सागरो सुश्च जीमुतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवत्करो वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता सर्वभूतनिषेवितः मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः सूर्यस्यामित तेजसः नाम्नामष्टशतं पुण्यं शुक्रेणोक्तं महात्मना प्रोक्तमेतत् स्वतं सुभूत्वा शुक्राश्च नारदः प्रोक्तं धौम्यश्च तदन्तरं धौम्या युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्नवान् सुरपितृगणयक्षसेवितं हयसुरनिशाचरसिद्धिवन्दितं वरकनकहूतासनप्रभं त्वमपि मनस्याभिदिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जाति स्मरतां सदा नरः स्मृति
च मेधां च सदं विन्दति पराम् इमं स्वन्तं देवरस्य यो नरः प्रकीर्तयेच्छुचिन् सुमना समाहितः विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसां यथेस्फीतान् घृणिर्मे शीर्षकं पातु सूर्य पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुच्छिन्दीनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं शूलामलिनाभिं मेकटिं पात्वराग्रणिः उरुः पातु गृहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला मित्रयन्तोद्भवत्तंस्तं तिरस्कर्तु ददक्षमः विरोधिनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम् सदा गदाधरस्यापि छेत्तुं किञ्च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनिः सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सगृणी सूर्यादित्य स्तपन् सविता रवि कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्धं यः पठेन्नरः तस्य मृत्युभयं नास्ति सुपुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पये तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु
दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। श्रीगणेशाय नमः। अथ श्री सूर्याष्टोत्तर शतनाम स्तोत्रम्। श्रीवैशम्पायन उवाच। शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितम्। धौम्येन तु यथा प्रोक्तं प्रार्थयसु महात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणुपते। सूर्योर्मा भगस्त्वष्टा पुषार्कः सविता रविः गभस्ति मानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्धो वैश्रवणो यमः। वैद्युतो जाठरश्चाङ्घ्रि रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पच्छामासा ऋतुस्तथा। संवत्सरकरो स्वस्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। कालाध्यक्षः वरुणः सागरो सुश्च जीमुतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवत्करो वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। सर्वभूतनिषेवितः मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुरादिदेवोदितेः सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। सूर्यस्यामित तेजसः नाम्नामष्टशतं पुण्यं शुक्रेणोक्तं महात्मना। प्रोक्तमेतत् स्वतं सुभूत्वा शुक्राश्च नारदः प्रोक्तं धौम्यश्च तदन्तरं। धौम्या युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्नवान्। सुरपितृगणयक्षसेवितं हयसुरनिशाचरसिद्धिवन्दितं। वरकनकहूतासनप्रभं त्वमपि मनस्याभिदेहि भास्करं। सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान्। लभेत जाति स्मरतां सदा नरः स्मृति च मेधां च सदं विन्दति पराम्। इमं स्वन्तं देवरस्य यो नरः प्रकीर्तयेच्छुचिन् सुमना समाहितः।
विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसां यथेष्पितान्। घृणिर्मे शीर्षकं पातु सूर्य पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुच्छिन्दीनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशूलामलिनाभिं मेकटिं पात्वराग्रणिः उरुः पातु गृहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला मित्रयन्तोद्भवतंस्तं तिरस्कर्तुं ददक्षमः विरोधिनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन् पुमान् न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किंच तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनिः सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सघृणी सूर्यादित्य स्तपन् सविता रवि कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सुपुत्रो विजये भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा अमन्दविदुषः पुंसो दातुं दद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या
शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। श्रीगणेशाय नमः। अथ श्री सूर्याष्टोत्तरशतनाम स्तोत्रम्। श्रीवैशम्पायन उवाच। शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितम्। धौम्येन तु यथा प्रोक्तं प्रार्थयसु महात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणुभूपते। सूर्योर्मा भगस्त्वष्टा पुषार्कः सविता रविः गभस्ति मानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्धो वैश्रवणो यमः। वैद्युतो जाठरश्चाङ्ग्री रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पच्छामासा ऋतुस्तथा। संवत्सरकरो स्वस्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। कालाध्यक्षः वरुणः सागरो शुश्च जीमुतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवत्करो वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। सर्वभूतनिषेवितः मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुर् आदिदेवोदितेः सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। सूर्यस्यामित तेजसः नाम्नामष्टशतं पुण्यं शुक्रेणोक्तं महात्मना। प्रोक्तमेतत् स्वतं सुभूत्वा शुक्राश्च नारदः प्रोक्तं धौम्यश्च तदन्तरं। धौम्या युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्नवान्। सुरपितृगणयक्षसेवितं हयसुरनिशाचरसिद्धिवन्दितं। वरकनकहूतासनप्रभं त्वमपि मनस्याभिदेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान्। लभेत जाति स्मरतां सदा नरः स्मृति च मेधां च सदं विन्दति पराम्। इमं स्वन्तं देवरस्य यो नरः प्रकीर्तयेच्छुचिन्सुमना समाहितः। विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसां यथेष्पितान्।
घृणिर्मे शीर्षकं पातु सूर्य पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुच्छिन्दीनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं शूलामलिनाभिं मेकटिं पात्वराग्रणिः उरुः पातु गृहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला मित्रयन्तोद्भवत्तंस्तं तिरस्कर्तु ददक्षमः विरोधिनस्तु सर्वत्र तदाचरण तत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम् सदा गदाधरस्यापि छेत्तुं किंच तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनिः सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सघृणी सूर्यादित्य स्तपन् सविता रवि कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सुपुत्रो विजये भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः।
श्री गणेशाय नमः। अथ श्री सूर्याष्टोत्तर शतनाम स्तोत्रम्। श्री वैशम्पायन उवाच। शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः। क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितम्। धौम्येन तु यथा प्रोक्तं प्रार्थयसु महात्मने। नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणुभूपते। सूर्योर्मा भगस्त्वष्टा पुषार्कः सविता रविः। गभस्ति मानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्धो वैश्रवणो यमः। वैद्युतो जाठरश्चाङ्ग्री रैन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पच्छामासा ऋतुस्तथा। संवत्सरकरो स्वस्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। कालाध्यक्षः वरुणः सागरो शुश्च जीमुतो जीवनोरिहा। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवत्करो वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। सर्वभूतनिषेवितः मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतुरादिदेवोदितेः सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः। सूर्यस्यामित तेजसः नाम्नामष्टशतं। पुण्यं शुक्रेणोक्तं महात्मना। प्रोक्तमेतत् स्वतं सुभूत्वा शुक्राश्च। नारदः प्रोक्तं धौम्यश्च तदन्तरम्। धौम्या युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्नवान्। सुरपितृगणयक्षसेवितं हयसुरनिशाचरसिद्धिवन्दितं। वरकनकहूतासनप्रभं त्वमपि मनस्याभिदेहि भास्करम्। सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान्। लभेत जाति स्मरतां सदा नरः। स्मृति च मेधां च सदं विन्दति पराम्। इमं स्वन्तं देवरस्य यो नरः प्रकीर्तयेच्छुचिन् सुमना समाहितः। विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसां यथेष्पितान्। घृणिर्मे शीर्षकं पातु सूर्यपातु ललाटकम्। आदित्यः पातु नेत्रे द्वे
श्रोते पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुच्छिन्दीनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं शूलामलिनाभिं मेकटिं पात्वराग्रणिः उरुः पातु गृहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला मित्रयन्तोद्भवत्तंस्तं तिरस्कर्तु ददक्षमः विरोधिनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम् सदा गदाधरस्यापि छेत्तुं किञ्च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनिः सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा स गृणी सूर्यादित्य स्तपन् सविता रवि कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्धं यः पठेन्नरः तस्य मृत्युभयं नास्ति सुपुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। श्रीगणेशाय नमः। अथ श्री सूर्याष्टोत्तर शतनाम स्तोत्रम्।
श्रीवैशम्पायन उवाच शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितम् धौम्येन तु यथा प्रोक्तं प्रार्थयसु महात्मने नाम्नामष्टोत्तरं पुण्यं सतं तच्छृणुभूपते सूर्योर्मा भगस्त्वष्टा पुषार्कः सविता रविः गभस्ति मानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्धो वैश्रवणो यमः वैद्युतो जाठरश्चाङ्ग्री रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पच्छामासा ऋतुस्तथा संवत्सरकरो स्वस्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः कालाध्यक्षः वरुणः सागरो सुश्च जीमुतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवत्करो वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता सर्वभूतनिषेवितः मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः सूर्यस्यामित तेजसः नाम्नामष्टशतं पुण्यं शुक्रेणोक्तं महात्मना प्रोक्तमेतत् स्वतं सुभूत्वा शुक्राश्च नारदः प्रोक्तं धौम्यश्च तदन्तरं धौम्या युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्नवान् सुरपितृगणयक्षसेवितं हयसुरनिशाचरसिद्धिवन्दितं वरकनकहूतासनप्रभं त्वमपि मनस्याभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जाति स्मरतां सदा नरः स्मृति च मेधां च सदं विन्दति पराम् इमं स्वन्तं देवरस्य यो नरः प्रकीर्तयेच्छुचिन्सुमना समाहितः विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसां यथेष्पितान् घृणिर्मे शीर्षकं पातु सूर्य पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां च त्रयी पातु
पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुच्छिन्दीनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं शूलामलिनाभिं मेकटिं पात्वराग्रणिः उरुः पातु गृहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला मित्रयन्तोद्भवतंस्तं तिरस्कर्तुं ददक्षमः विरोधिनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किंच तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनिः सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा स गृणी सूर्यादित्य स्तपन् सविता रवि कर्म साक्षी दिनमणे मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सुपुत्रो विजये भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। श्रीगणेशाय नमः। अथ श्री सूर्याष्टोत्तरशतनामी स्तोत्रम्। श्रीवैशम्पायन उवाच शृणुष्वावहितो राजन्
शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितम् धौम्येन तु यथा प्रोक्तं प्रार्थयसु महात्मने नाम्नामष्टोत्तरं पुण्यं सतं तच्छृणुभूपते सूर्योर्मा भगस्त्वष्टा पुषार्कः सविता रविः गभस्ति मानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्धो वैश्रवणो यमः वैद्युतो जाठरश्चाङ्ग्री रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पच्छामासा ऋतुस्तथा संवत्सरकरो स्वस्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः कालाध्यक्षः वरुणः सागरो सुश्च जीमुतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवत्करो वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता सर्वभूतनिषेवितः मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुर् आदिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः सूर्यस्यामित तेजसः नाम्नामष्टशतं पुण्यं शुक्रेणोक्तं महात्मना प्रोक्तमेतत् स्वतं सुभूत्वा शुक्राश्च नारदः प्रोक्तं धौम्यश्च तदन्तरं धौम्या युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्नवान् सुरपितृगणयक्षसेवितं हयसुरनिशाचरसिद्धिवन्दितं वरकनकहूतासनप्रभं त्वमपि मनस्याभिदिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जाति स्मरतां सदा नरः स्मृति च मेधां च सदं विन्दति पराम् इमं स्वन्तं देवरस्य यो नरः प्रकीर्तयेच्छुचिन्सुमना समाहितः विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसां यथेष्पितान् घृणिर्मे शीर्षकं पातु सूर्यपातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्टांशु
धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुच्छिन्दीनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं शूलामलिनाभिं मेकटिं पात्वराग्रणिः उरुः पातु गृहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला मित्रयन्तोद्भवत्तंस्तं तिरस्कर्तु ददक्षमः विरोधिनस्तु सर्वत्र तदाचरण तत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन् पुमान् न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम् सदा गदाधरस्यापि छेत्तुं किंच तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनिः सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सगृणी सूर्यादित्य स्तपन् सविता रवि कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सुपुत्रो विजये भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। श्रीगणेशाय नमः। अथ श्री सूर्याष्टोत्तर शतनाम स्तोत्रम्। श्रीवैशम्पायन उवाच। शृणुष्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितम्।
धौम्येन तु यथा प्रोक्तं प्रार्थयसु महात्मने नाम्नामष्टोत्तरं पुण्यं सतं तच्छृणुभूपते सूर्योर्मा भगस्त्वष्टा पुषार्कः सविता रविः गभस्ति मानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्धो वैश्रवणो यमः वैद्युतो जाठरश्चाङ्ग्री रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पच्छामासा ऋतुस्तथा संवत्सरकरो स्वस्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः कालाध्यक्षः वरुणः सागरो सुश्च जीमुतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवत्करो वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता सर्वभूतनिषेवितः मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः सूर्यस्यामित तेजसः नाम्नामष्टशतं पुण्यं शुक्रेणोक्तं महात्मना प्रोक्तमेतत् स्वतं सुभूत्वा शुक्राश्च नारदः प्रोक्तं धौम्यश्च तदन्तरं धौम्या युधिष्ठिरः प्राप्य सर्वान् कामान् अवाप्नवान् सुरपितृगणयक्षसेवितं हयसुरनिशाचरसिद्धिवन्दितं वरकनकहूतासनप्रभं त्वमपि मनस्याभिदिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जाति स्मरतां सदा नरः स्मृति च मेधां च सदं विन्दति पराम् इमं स्वन्तं देवरस्य यो नरः प्रकीर्तयेच्छुचिन् सुमना समाहितः विमुच्यते शोकदवाग्निसागराल्लभेत् कामान् मनसां यथेष्पितान्।